लोकनाथं महद्भूतं सर्वभूतवभूतवान् एषे सर्वधर्माणां धर्मोऽधिकमोपदः यद्भक्त्या पुण्डरीकाक्षं समैरक्षेन्द्रश्रदः परमं यो महत्तेजः परमं यो महत्तपः परमं यो महत्प्रह्मा परमं यः परायणः पवित्राणां पवित्रं यो मङ्गलानां दैवतं दैवतानां च भूतानां यो विहर्तृकात् यदा सर्वाणि भूतानि भवत्यादि युगागमे यशेषाप्रलयं याते पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विश्वनामसहस्रं ते षड्भावभयापः यानि नामानि गौणानि विख्यातानि महात्मनः विश्ववर्गीतानि तानि वक्ष्यामि भूतये ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दो द्रष्टुं तथा देव भगवान् देवकीसुतः अमृतांशुं हृदयं तस्य शलाघाधरहित्यस्त्रम्भ्रमेतियोनिः युगोसुदर्शनकालैतिकबन्धः श्याम पीत कौशेय वासं श्रीमत्ताटं कौस्तुभ वासनाथं